अथ अर्गलास्तोत्रम्। ॐ अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठाङ्गत्वेन जपे विनियोगः। ॐ नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभ विद्रावी विधात्रवरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। महिषासुरनिर्नाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। रक्तबीजवदे देवी चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। शुम्भयस्य वनिशुम्भस्य धूम्राक्षसमर्दिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। वन्दिताग्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। नतेभ्य सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि दिशो जहि। स्तुवद्भव्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। चण्डिके सततं ये त्वामर्चयन्ति भक्तिदः रूपं देहि जयं देहि यशो देहि दिशो जहि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि दिशितां नाशं विदेहि बलमुच्चकै रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि दिशो जहि। सुरासुरशिरोरत्न निगृष्णशरण्यम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि। विद्यावन्तं यशस्वस्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि दिशो जहि। प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि दिशो जहि। चतुर्भुजे चतुर्वक्त संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि। कृष्णेन संस्तुते देवी शश्वद्भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि। हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि। इन्द्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी प्रचण्ड दौर्दण्ड्य दैत्यदर्प विनाशिनी रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी भक्तजनोदाम दत्तानन्दयो अम्बिके रूपं देहि जयं देहि यशो देहि दिशो जहि। पत्नीं मनोरमां देहि मनोवृत्तानुतारिणीं दुर्गसंसारस्य सकुलोद्भवम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्ततिसङ्ख्या वरमाप्नोति सम्पदाम्। ॐ श्रीदेव्यार्गलास्तोत्रं सम्पूर्णम्।